ಗುರುಭಜನೆ. ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸು ಬಾ ಗುರುದೇವ. ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸು ಬಾ ಗುರುದೇವ, ನಿನ್ನ ದಯೆಯೊಂದಿರಲು ಧನ್ಯಬಹುದೀ ಜೀವ. ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸು ಬಾ ಗುರುದೇವ, ನಿನ್ನ ಮಯೆಯೊಂದಿರಲು ಧನ್ಯಬಹುದೀ ಜೀವ. ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸು ಬಾ ಗುರುದೇವ. ಜನುಮ ಜನುಮದಲ್ಲಿ ಬಂಧನದಿ ಸಿಲುಕಿದೆ, ಈ ಜನುಮದಲ್ಲಿ ನೀನು ಇಂದೆನಗೆ ನಿಲುಕಿದೆ. ಜನುಮ ಜನುಮದಲ್ಲಿ ಬಂಧನದಿ ಸಿಲುಕಿದೆ, ಈ ಜನುಮದಲ್ಲಿ ನೀನು ಇಂದೆನಗೆ ಸಿಲುಕಿದೆ. ಆತ್ಮಜ್ಞಾನದಿನಲಿಯೇ ಕಾತರಿಸಿ ನಾ ಬಂದೆ, ಆತ್ಮಜ್ಞಾನದಿನಲಿಯೇ ಕಾತರಿಸಿ ನಾ ಬಂದೆ. ಪರಮಾತ್ಮನನು ಕಂಡ ಯೋಗೀಶ ನೀನೆಂದೆ, ಪರಮಾತ್ಮನನು ಕಂಡ ಯೋಗೀಶ ನೀನೆಂದೆ. ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸು ಬಾ ಗುರುದೇವ. ಜ್ಞಾನ ವೈರಾಗ್ಯಗಳ ಗಳಿಸುವ ಬಲ ನೀಡು, ಮೌನದ ಧ್ಯಾನದಲ್ಲಿ ತನುವ ಮರೆವಲು ಮಾಡು. ಜ್ಞಾನ ವೈರಾಗ್ಯಗಳ ಗಳಿಸುವ ಬಲ ನೀಡು, ಮೌನದ ಧ್ಯಾನದಲ್ಲಿ ತನುವ ಮರೆವಲು ಮಾಡು. ನೀನಿರದೆ ಸಾಧನೆ ವ್ಯರ್ಥದ ವೇದನೆ, ನೀನಿರದೆ ಸಾಧನೆ ವ್ಯರ್ಥದ ವೇದನೆ. ಅಜ್ಞಾನವನು ಅಳಿಸಿ ಸತ್ಯ ಜ್ಞಾನವ ನೀಡು, ಅಜ್ಞಾನವನು ಅಳಿಸಿ ಸತ್ಯ ಜ್ಞಾನವ ನೀಡು. ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸು ಬಾ ಗುರುದೇವ. ಹಸುಳೆಯೆಂದೆಣಿಸುತ್ತ ತಪ್ಪುಗಳ ಮನ್ನಿಸು, ಹೃದಯದೊಳು ಬೆಳಕಿತ್ತು ಬಾಳನಾಗಿಸು ಸೊಗಸು. ಹಸುಳೆಯೆಂದೆಣಿಸುತ್ತ ತಪ್ಪುಗಳ ಮನ್ನಿಸು, ಹೃದಯದೊಳು ಬೆಳಕಿತ್ತು ಬಾಳನಾಗಿಸು ಸೊಗಸು. ನಿನ್ನ ಸೇವಿಸುತ್ತಲೇ ಜಗಕ್ಕೆ ಸೇವೆಯ ದೈವ, ನಿನ್ನ ಸೇವಿಸುತ್ತಲೇ ಜಗಕ್ಕೆ ಸೇವೆಯ ದೈವ. ಶಕ್ತಿಯನು ಬುದ್ಧಿಯನು ಇತ್ತು ಉದ್ಧರಿಸುವ, ಶಕ್ತಿಯನು ಬುದ್ಧಿಯನು ಇತ್ತು ಉದ್ಧರಿಸುವ. ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸು ಬಾ ಗುರುದೇವ, ನಿನ್ನ ದಯೆಯೊಂದಿರಲು. ಧನ್ಯಬಹುದಿ ಜೀವ ಎನ್ನ ಮನ ಮಂದಿರದಿ ನೆಲೆಸುವ ಗುರುದೇವ, ನೆಲೆಸುವ ಗುರುದೇವ, ನೆಲೆಸುವ ಗುರುದೇವ. ಆರತಿ ಎತ್ತುವರು ನಾರಿಯರು, ಆರತಿ ಎತ್ತುವರು ನಾರಿಯರು, ಆರತಿ ಎತ್ತುವರು. ಎತ್ತುವರು ಮುತ್ತನ್ನು ಸುತ್ತಿದ ತಟ್ಟೆಯೊಳು, ಎತ್ತುವರು ಮುತ್ತನ್ನು ಸುತ್ತಿದ ತಟ್ಟೆಯೊಳು, ಹತ್ತಾವತಾರದಿ ಮೆರೆಯುವಗೆ ಭಕ್ತರ ಪಾಲಿಪ ಚಿತ್ತ ಜನಯ್ಯನಿಗೆ ಆರತಿ ಎತ್ತುವರು ನಾರಿಯರು, ಆರತಿ ಎತ್ತುವರು. ಮಂಗಳಾತ್ಮಕನಿಗೆ ನಾಗಾಶಯನನಿಗೆ, ಮಂಗಳಾತ್ಮಕನಿಗೆ ನಾಗಾಶಯನನಿಗೆ, ಅಂಗಾಜನಯ್ಯ ಶ್ರೀರಂಗನಿಗೆ, ಕಂಗಾಳಿಗಾನಂದ ಶೃಂಗಾರ ಕೃಷ್ಣನಿಗೆ ಆರತಿ ಎತ್ತುವರು ನಾರಿಯರು, ಆರತಿ ಎತ್ತುವರು. ಎತ್ತುವರು ಮುತ್ತನ್ನು ಸುತ್ತಿದ ತಟ್ಟೆಯೊಳು, ಎತ್ತುವರು ಮುತ್ತನ್ನು ಸುತ್ತಿದ ತಟ್ಟೆಯೊಳು, ಹತ್ತಾವತಾರದಿ ಮೆರೆಯುವಗೆ ಭಕ್ತರ ಪಾಲಿಪ ಚಿತ್ತ ಜನಯ್ಯನಿಗೆ ಆರತಿ ಎತ್ತುವರು ನಾರಿಯರು, ಆರತಿ ಎತ್ತುವರು. ಹಸ್ತಾಮಲಕ ಸ್ತೋತ್ರಂ. ಕಸ್ತ್ವಂ ಶಿಶೋಕಸ್ಯ ಕುತೋಸಿ ಗಂತ, ಕಿಂ ನಾಮ ತೇ ತ್ವಂ ಕುತ ಆಗತೋಸಿ, ಏತನ್ಮಯೋಕ್ತಂ ವದ ಚಾರ್ಭಕತ್ವಂ ಮತ್ಪ್ರೀತಯೇ ಪ್ರೀತಿ ವಿವರ್ಧನೋಸಿ. ನಾಹಂ ಮನುಷ್ಯೋ ನ ಚ ದೇವಯಕ್ಷೋ ನ ಬ್ರಾಹ್ಮಣ ಕ್ಷತ್ರಿಯ ವೈಶ್ಯ ಶೂದ್ರಾ ನ ಬ್ರಹ್ಮಚಾರಿ ನ ಗೃಹೇ ವನಸ್ಥೋ ಭಿಕ್ಷುರ್ನ ಚಾಹಂ ನಿಧಬೋಧರೂಪಃ. ನಿಮಿತ್ತಂ ಮನಶ್ಚಕ್ಷುರಾದಿ ಪ್ರವೃತ್ತೌ ನಿರಸ್ತಾಖಿಲೋಪಾಧಿರಾಕಾಶಕಲ್ಪಃ ರವಿರ್ಲೋಕಚೇಷ್ಟಾ ನಿಮಿತ್ತಂ ಯಥಾಯಃ ಸ ನಿತ್ಯೋಪಲಬ್ಧಿ ಸ್ವರೂಪೋಹಮಾತ್ಮಾ. ಯಮಗ್ನುಷ್ಣವನ್ನಿತ್ಯಬೋಧಸ್ವರೂಪಂ ಮನಶ್ಚಕ್ಷುರಾದೀನ್ಯಬೋಧಾತ್ಮಕಾನಿ ಪ್ರವರ್ತಂತ ಆಶ್ರಿತ್ಯ ನಿಷ್ಕಂಪಮೇಕಂ ಸ ನಿತ್ಯೋಪಲಬ್ಧಿ ಸ್ವರೂಪೋಹಮಾತ್ಮಾ. ಮುಖಾಭಾಸಕೋ ದರ್ಪಣೇ ದೃಶ್ಯಮಾನೋ ಮುಖತ್ವಾತ್ ಪೃಥಕ್ತ್ವೇನ ನೈವಾಸ್ತಿ ವಸ್ತು ಚಿದಾಭಾಸಕೋಧೀಷು ಜೀವೋಪಿ ತದ್ವತ್ ಸ ನಿತ್ಯೋಪಲಬ್ಧಿ ಸ್ವರೂಪೋಹಮಾತ್ಮಾ. ಯಥಾ ದರ್ಪಣಾಭಾವ ಆಭಾಸಹಾನೋ ಮುಖಂ ವಿದ್ಯತೆ ಕಲ್ಪನಾಹೀನಮೇಕಂ ತಥಾ ದಿವಿಯೋಗೇ ನಿರಾಭಾಸಕೂಯಃ ಸ ನಿತ್ಯೋಪಲಬ್ಧಿ ಸ್ವರೂಪೋಹಮಾತ್ಮಾ. ಮನಶ್ಚಕ್ಷುರಾದಿರ್ವಿಯುಕ್ತಃ ಸ್ವಯಂ ಯೋ ಮನಶ್ಚಕ್ಷುರಾದಿರ್ಮನಶ್ಚಕ್ಷುರಾದಿ ಮನಶ್ಚಕ್ಷುರಾದಿರಗಮ್ಯಸ್ವರೂಪಃ ಸ ನಿತ್ಯೋಪಲಬ್ಧಿ ಸ್ವರೂಪೋಹಮಾತ್ಮಾ. ಯ ಏಕೋ ವಿಭಾತಿ ಸ್ವತಃ ಶುದ್ಧಚೇತಾ ಪ್ರಕಾಶಸ್ವರೂಪೋಪಿ ನಾನೇವ ದಿಶು ಶರಾವೋದಕಸ್ಥೋ ಯಥಾ ಭಾನುರೇಕಃ ಸ ನಿತ್ಯೋಪಲಬ್ಧಿ ಸ್ವರೂಪೋಹಮಾತ್ಮಾ. यथानेकचक्षुप्रकाशो रविर्न क्रमेण प्रकाशीकरोति प्रकाश्यम्। अनेकाधियो यः तथैकप्रबोधः स नित्योपलब्धिस्वरूपोऽहमात्मा। विवस्वत्प्रभातं यथा रूपमक्षम् प्रगृह्णाति नाभातमेवं विवस्वा। यदा भात आभासयत्यक्षमेकः स नित्योपलब्धिस्वरूपोऽहमात्मा। यथा सूर्य एकोऽप्यनेकश्चलासु स्थिरास्वप्यनन्यद्विभाव्यस्वरूपः। चलासु प्रभिन्नासु दिश्वेक एव स नित्योपलब्धिस्वरूपोऽहमात्मा। घनच्छन्न दृष्टिर्घनच्छन्नमर्कम् यथा निष्प्रभं मन्यते चातिमूढः तथा बद्धवद्भाति यो मूढदृष्टे स नित्योपलब्धिस्वरूपोऽहमात्मा। समस्तेषु वस्तुष्वनुस्यूतमेकम् समस्तानि वस्तूनि यन्न स्पृशन्ति वियद्वः सदा शुद्धमच्चस्वरूपम् स नित्योपलब्धिस्वरूपोऽहमात्मा। उपाधौ यथा भेदता सन्मणिना तथा भेदता बुद्धिभेदेषु तेऽपि। यथा चन्द्रिकाणां जले चञ्चलत्वं तथा चञ्चलत्वं तवापीह विष्णो तथा चञ्चलत्वं तवापीह विष्णो तथा चञ्चलत्वं तवापीह विष्णो। शारदा स्तुतिः। कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। ॐ शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। ह्रीं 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 हृद्यबीजे शशिरुचि विमले कल्पविस्पष्टशोभे भव्ये भव्यानुकूले कुमतिवददये विश्ववन्द्याङ्घ्रिपद्मे दिव्ये पद्मोपनिष्ठे प्रणतजना मनोमोदसम्पादयत्री प्रोत्फुल्लज्ञानकोटे हरिजनिरहिते देवि संसारसारे। ऐं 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 जाप्यतुष्टे मरुचिः मकुटे वल्लकी व्यग्रहस्ते मातर्मातर्नमस्ते दह दह। जडतां देहि बुद्धिं प्रशस्तां। विद्ये वेदान्तगीते श्रुतिपरे पठिते मोक्षदे मुक्तिमार्गे मार्गातीतस्वरूपे भव मम वरदे शारदे शुभ्रवर्णे। धीं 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 धारणाख्ये धृतिमती नुतिभिर्नामभिः कीर्तनीये नित्ये नित्यानुनीते मुनिवर नमिते नूतने वै पुराणे। पुण्ये पुण्यप्रवाहे हरिहर नमिते पूर्णतत्त्वे सुवर्णे मातर्मात्रार्थतत्त्वे मतिमति मतिरे माधवे प्रीतियुक्ते। क्लीं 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 सुस्वरूपे दह दह दुरितं पुस्तकव्यग्रहस्ते सन्तुष्टाकारचित्ते स्मितमुखी शुभदे जृम्भणी स्तम्भविद्ये। मेधे मुग्धप्रबोधे मम कुरु कुमतिद्वान्तविध्वंसमीढ्ये दीर्घो वाग्भारती त्वं कविवर रसने सिद्धिदे सिद्धविद्ये। सौं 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 शक्तिबीजे कमलभवा मुखाम्भोजभानुस्वरूपे रूपे रूपप्रकाशे सकलगुणमये निर्गुणे निर्विकारे। न स्थूले नैव सूक्ष्मेऽप्यविदितविभवे जाप्यविज्ञानतत्त्वे विश्वे विश्वान्तराळे सुरवर नमिते निष्कळे नित्यशुद्धे। श्रीं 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 बीजरूपे मम खलु रसनां मा कदाचित्त्वजत्वं मा मे बुद्धिर्विरुद्धा भवतु मम मनो पातु मां देवि पापात्। मा मे दुःखं कदाचित् क्वचिदपि समये पुस्तकेनाकुलत्वं शास्त्रे वादे कवित्वे प्रसरतो मम धीर्मास्तु कुण्ठा कदापि। इत्येतैः श्लोकमुख्यैः प्रतिदिनं उषसि स्तौति यो भक्तिनम्रो वाण्या वाचस्पतेरप्यतिशयति विभो वाक्पटुत्वं च शीघ्रम्। सस्यादिष्टार्थलाभे सुतमिव सततं शारदा पातु देवी सौभाग्यं सत्यलोके प्रसरतु कविता विघ्नमस्तं प्रयातु। निर्विघ्नं तस्य विद्या प्रभवतु सततं प्रस्तुतग्रन्थबोधः कीर्तिस्त्रैलोक्यमध्ये निवसतु वदने शारदा तस्य साक्षात्। दीर्घायुर्लोकपूज्यो गुणनिधिः अनिशं राजमान्यो वदान्यो वाग्देव्याः सम्प्रसादात् त्रिजगति विजयी जायते सत्सभासु। वाग्देव्याः सम्प्रसादात् त्रिजगति विजयी जायते सत्सभासु। श्रीराजराजेश्वरी मन्त्रस्तवराजः। कल्याणायतपूर्णचन्द्रवदना प्राणेश्वरा नन्दिनी पूर्णा पूर्णतरां परेशमहिषी पूर्णामृता स्वादिनी सम्पूर्णां परमोत्तमामृतकलां विद्यावतीं भारतीं श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी एकारादिसमस्तवर्णविविधाकारैकचिद्रूपिणी चैतन्यात्मकचक्रराजनिलया चक्रान्तसञ्चारिणी भावाभावविभाविनीं भवपरां सद्भक्तिचिन्तामणि श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी ईशादिक्परयोगवृन्दविदिता स्वानन्दभूतां परां पश्यन्तीं तनुमध्यमां विलसिनी श्रीवैखरी रूपिणी आत्मानात्मविचारिणीं विवरगां विद्यां त्रिबीजात्मिका श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी लक्ष्यालक्ष्यनिरीक्षणां निरुपमां रुद्राक्षमालाधरा त्र्यक्षार्धाकृतिदक्षवंशकलिका दीर्घाक्षि दीर्घस्वरा भद्रां भद्रवरप्रदां भगवतीं भद्रेश्वरी मुद्रिणी श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी ह्रीं बीजागतनादबिन्दुभरितां ओङ्कारनादात्मिका ब्रह्मानन्दघनोदरीं गुणवतीं ज्ञानेश्वरीं ज्ञानदा इच्छाज्ञानकृतिं महीगतवतीं गन्धर्वसंसेविता श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी हर्षोन्मत्तसुवर्णपात्रभरितां पीनोन्नतां घूर्णितां ओङ्कारप्रियशब्दजालनिरता सारस्वतोल्लासिनी सारा सारविचारचारुचरितां वर्णाश्रमाकारिणी श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी सर्वेषाङ्गविहारिणीं सकरुणां सन्नादिनीं नादिनीं संयोगप्रियरूपिणीं प्रियवतीं प्रीतां प्रतापोन्नतां सर्वान्तर्गतशालिनीं शिवतनूं सन्दीपिनीं दीपिनीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरी कर्मा कर्मविवर्जितां कुलवतीं कर्मप्रदां कौलिनीं। कारुण्याम्बुधि सर्वकामनिरता सिन्धुप्रियोल्लासिनी पञ्चब्रह्मसनातनासनगता गेयां सुयोगान्विता श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी अस्त्युत्कुम्भनिभस्तनद्वितयतः पीनोन्नता दानभा आराध्याभरणां नरेन्द्रविनुता शृङ्गारपीठालया योन्याकारकयोनिमुद्रितकरा नित्यां नवर्णात्मिका श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी लक्ष्मी लक्षणपूर्णभक्तवरदा लीला विनोदस्थिता लाक्षारञ्जितपादपद्मयुगला ब्रह्मेन्द्रसंसेविता लोकालोकितलोककामजननीं लोकाश्रयाङ्कस्थिता श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी ह्रीङ्काराश्रितशङ्करप्रियतनुं श्रीयोगपीठेश्वरी माङ्गल्यायुतपङ्कजाभनयना माङ्गल्यसिद्धिप्रदा तारुण्येन विशेषिताङ्गसुमः लावण्यसंशोभिता श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी सर्वज्ञानकलावतीं सकरुणां सर्वेश्वरीं सर्वगा सत्यां सर्वमयीं सहस्रदलजा सत्त्वार्णवोपस्थिता सङ्गासङ्गविवर्जितां सुखकरीं बालार्ककोटिप्रभां श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी आदिक्षान्तसुवर्णबिन्दसुतनुं सर्वाङ्गसंशोभिता नानावर्णविचित्रचित्रचरिता चातुर्यचिन्तामणि चित्रानन्दविदायिनीं सुचपलां कोटत्रयाकारिणीं श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी लक्ष्मीशानविधीन्द्रचन्द्रमकुटादि अष्टाङ्गपीठाश्रिता सूर्येन्द्राग्निमयैकपीठनिलया त्रिस्तां त्रिकोणेश्वरी गोप्त्रीं गर्वनिगर्वितां गगनगा गङ्गा गणेशप्रिया श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी ह्रीं कोटत्रयरूपिणीं समयिनीं संसारिणीं हंसिनीं वामाचारपरायिणीं सुकुलजा बीजावतीं मुद्रिणीं कामाक्षीं करुणार्द्रचित्तसहितां श्रीं श्रीं त्रिमूर्त्यम्बिका श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी या दिव्या शिवकेशवादिजननी। या वै जगन्मोहिनी। या ब्रह्मादिपिपीलिकान्तजगदा नन्दैकसन्दायिनी। या पञ्चप्रणवद्विरेपनलिनी या चित्कलामालिनी। सा पायात्परदेवता भगवती श्रीराजराजेश्वरी। सा पायात्परदेवता भगवती श्रीराजराजेश्वरी। सा पायात्परदेवता भगवती श्रीराजराजेश्वरी।